गुरुदेव महेश्वर गुरु साक्षात् परब्रह्म मुख्यतः गुणीपदेन द्रव्यस्य ग्रहणं भवति गुणगुणिनो समवाय सम्बन्धः भवति गन्धः यथा पृथिव्यां वर्तते रूपं पृथिव्यां जले तेजसि च वर्तते समवाय सम्बन्धेन वर्तते क्रिया क्रियावतः क्रिया पंचसु द्रव्येषु मूर्तद्रव्येषु पृथिवी जलं तेजः वायुः मनस्सु पंचसु द्रव्येषु तिष्ठति तत्र समवाय सम्बन्धः भवति जाति व्यक्तिः व्यक्तिपदेन जातिमान् ग्राह्य तर्हि जाति द्रव्यगुणकर्मसु त्रिषु तिष्ठति यथा द्रव्ये घटे घटत्वम् अस्ति द्रव्ये द्रव्यत्वम् अस्ति गुणे गुणत्वम् अस्ति तत् सर्वं यदि घटे घटत्वं समवायसम्बन्धेन तिष्ठति द्रव्यत्वं द्रव्ये समवायसम्बन्धेन तिष्ठति जाति व्यक्तिः इदम् उदाहरणं पुनश्च विशेषाः नित्यद्रव्येषु तिष्ठन्ति विशेषस्य कः परिचयः इति अद्य वयं चर्चां करिष्यामः तर्हि एतावता अस्माभिः किं ज्ञातव्यं द्रव्याणि नवद्रव्येषु पृथिव्यादि चतुष्टयस्य परमाणवः आकाशादि पञ्चकञ्च नित्यद्रव्याणि भवन्ति तेषु नित्यद्रव्येषु विशेषाः समवायसम्बन्धेन तिष्ठन्ति इति द्वयोः सम्बन्धयोः चर्चा अस्माभिः कृता आसीत् तदनन्तरं गुणस्य चर्चा अस्माभिः सामान्यरूपेण विहिता तत्र 24 गुणाः तेषां नामानि भवन्तः जानन्ति एव तत्र तेषां किञ्चित् वैशिष्ट्यम् अस्माभिः चर्चितं चक्षुर्मात्रग्राह्यः गुणः रूपं भवति त्वगेन्द्रियमात्रग्राह्यः गुणः स्पर्शः भवति गन्धः घ्राणेन्द्रियेण गृह्यते रसः रसनेन्द्रियेण गृह्यते शब्दः श्रोत्रेन्द्रियेण गृह्यते पुनश्च बुद्धि सुख दुःख इच्छा द्वेष प्रयत्नाः एते गुणाः मनोग्राह्याः सन्ति मनसा एते गुणाः गृह्यन्ते अत्र यः ध्यातव्यः विषयः अस्ति चक्षुस्त्वं मनांसि एतानि त्रीणि इन्द्रियाणि द्रव्यस्य ग्राहकाणि द्रव्यस्य प्रत्यक्षं कुर्वन्ति पुनश्च घ्राणरसनश्रोत्राणि द्रव्याग्राहकाणि द्रव्यग्राहकाणि नाम चक्षुस्त्वं मनांसि द्रव्यग्राहकाणि नाम द्रव्यस्यापि प्रत्यक्षं कुर्वन्ति गुणादीनां तु कुर्वन्ति एव किन्तु घ्राणरसनश्रोत्राणि गुणादीनामेव प्रत्यक्षं कुर्वन्ति द्रव्यस्य प्रत्यक्षं न कुर्वन्ति द्रव्यग्रहणसामर्थ्यं घ्राणरसनश्रोत्रेषु नास्ति इति अवगन्तव्यम् तदनन्तरं गुणविषये अस्माभिः चर्चा कृता गुणाः द्रव्येषु एव तिष्ठन्ति गुणाः द्रव्येषु समवायसम्बन्धेन तिष्ठन्ति पुनश्च सर्वमपि द्रव्यं गुणवत् भवति नवसु अपि द्रव्येषु गुणाः सन्ति किमपि द्रव्यं निर्गुणं न भवति पुनश्च गुणाः द्रव्येषु समवायसम्बन्धेन तिष्ठन्ति एते अत्यन्तं सामान्याः विषयाः परन्तु एतेषां सम्यक् बोधः अपेक्षितः पुनश्च नवद्रव्येषु 24 गुणेषु मध्ये संख्या परिमाण पृथक् संयोग विभागाः एते पंचगुणाः तथा सन्ति ये सर्वेषु द्रव्येषु नाम नवद्रव्येषु विद्यन्ते तदनन्तरम् एकः श्लोकः अस्माभिः पठितः तस्मिन् श्लोके लिखितं वर्तते कस्मिन् कस्मिन् द्रव्ये कति गुणाः सन्ति के गुणाः सन्ति इति अत्र लिखितं नास्ति परन्तु संख्या उक्ता वर्तते श्लोकः भवद्भिः ज्ञायते वायोर्नवैकादशतेजसो गुणाः जलक्षिति प्राणभृतां 14 दिक्कालयोः 5 षडे वचां वरे महेश्वरेष्टौ मनसस्तथैव च
तदनन्तरं कर्मणः परिचय पंचकर्माणि उत्क्षेपणम् अपक्षेपणम् आकुञ्चनं प्रसारणं गमनं कर्म अपि द्रव्ये एव समवायसम्बन्धेन तिष्ठति किन्तु पञ्चद्रव्येषु एव न तु सर्वेषु द्रव्येषु तानि च पञ्चद्रव्याणि पृथिवी जलं तेजः वायुः मनांसि एतेषां नाम अस्ति मूर्तद्रव्याणि। तर्हि अस्माभिः किम् अवगन्तव्यमिति चेत् मूर्तद्रव्येषु क्रिया समवायसम्बन्धेन तिष्ठति। एतद् अस्माभिः ह्यस्तनदिवसे यद् अस्माभिः चर्चितं चर्चा विहिता। अद्य इतः परं वयं गमिष्यामः। मम ध्वनिः सर्वैः सम्यक् श्रूयते? इदानीम् अहं मन्ये अत्र चाट् द्रष्टुं न शक्नोमि। सम्यक् श्रूयते, सम्यक् श्रूयते। ओम्, एवम्, इदानीं ध्वनिः सम्यक् श्रूयते। अहम् अग्रे गच्छामि। द्रव्यं गुणः कर्म सामान्य परिचयः। किंचित एक इदानीं सामान्य परिचय विषये वयं चर्चां कुर्मः। सामान्यमेव जातिः कथ्यते। सामान्यस्य अपरं नाम जातिः। लोके जाति शब्देन यः अर्थः अवगम्यते सः अर्थः नैव ग्राह्यः। सामान्यस्य अपरं नाम जातिः। यथा घटत्वं, तत्र उदाहरणानि दत्तानि सन्ति। घटत्वं जाति, पटत्वं जाति, मठत्वं जाति, मनुष्यत्वं जाति। तस्य कः परिचयः, किं वैशिष्ट्यम् इति चेत् जाति सामान्यं नित्यं भवति। अत्र अहं सामान्यं नित्यं भवति। पुनश्च नित्यं भवति नाम जातेः उत्पत्तिर्न भवति। यथा घटत्वं किमस्ति, घटत्वं सर्वेषु घटेषु विद्यते। घटः उत्पद्यते, घटः विनश्यति, परन्तु घटत्वं नोत्पद्यते न वा विनश्यति। अतः घटत्वं नित्यं भवति। तथैव पटत्वमपि, पटः उत्पद्यते विनश्यति, परन्तु पटत्वं नोत्पद्यते न विनश्यति, अतः नित्यं भवति। तथैव सामान्यम् एकं भवति। एकं भवति इत्यस्य नाम किं, सर्वेषु घटेषु विद्यमानं घटत्वम् एकमेव। घटत्वं नाना नास्ति, अतः सामान्यम् एकं भवति। अनेकसमवेतं भवति। अनेकसमवेतं भवति इत्यस्य अर्थः भवति अनेकेषु समवायसम्बन्धेन तिष्ठति। अनेकसमवेतं नाम अनेकेषु समवायसम्बन्धेन तिष्ठति। अनेकेषु समवायसम्बन्धेन तिष्ठति। यथा घटत्वं यदस्ति तच्च घटत्वम् अनेकेषु घटेषु समवायसम्बन्धेन तिष्ठति। भवद्भिः ज्ञातमेव जातिः सामान्यं द्रव्यगुणकर्मसु त्रिषु समवायसम्बन्धेन तिष्ठति। अतः घटत्वमपि जाति इति रीत्या घटत्वं सर्वेषु घटेषु समवायसम्बन्धेन तिष्ठति। पटत्वम् अनेकेषु पटेषु समवायसम्बन्धेन तिष्ठति। मठत्वं मनुष्यत्वम् अनेकेषु मनुष्येषु समवायसम्बन्धेन तिष्ठति। अतः सामान्यं नित्यं भवति, सामान्यम् एकं भवति, सामान्यम् अनेकेषु समवायसम्बन्धेन तिष्ठति इति सामान्यस्य विषये अस्माभिः ज्ञातव्यः। अग्रे गच्छामि। एक व्यक्ति मात्र वृत्तिस्तु न जातिः। अयम् अत्यन्तं महत्वपूर्ण विषयः अस्ति। सामान्यस्य विषये यदा वयम् अध्ययनं कुर्मः, एक व्यक्ति मात्र वृत्तिस्तु न जातिः। यतोहि अस्माभिः सद्य एव प्रतिपादितं सामान्यम् अनेकेषु समवायसम्बन्धेन तिष्ठति। जातिः समुदायवृत्तिधर्मः। एकस्मिन् एव एकस्यामेव व्यक्तौ जातिः न तिष्ठति। यथा अत्र अस्माभिः उदाहरणं दत्तमस्ति आकाशत्वं। तर्हि इदानीं प्रश्नः अस्ति आकाशत्वं जातिः अस्ति न वा इति। तर्हि आकाशत्वम् आकाशे तिष्ठति। आकाशः द्रव्यं, तर्हि सामान्य नियमानुसारं द्रव्ये जातिः तिष्ठति। तर्हि आकाशे आकाशत्वं तिष्ठति न वा, तर्हि उच्यते आकाशे आकाशत्वं तिष्ठति। परन्तु आकाशत्वं जातिः अस्ति न वा इति प्रश्नः सति तत्र वक्तव्यं भवति आकाशत्वं न जाति।
कुतः आकाशत्वम् आकाशे तिष्ठति, आकाश एक एव व्यक्ति अस्ति, आकाश नाना नास्ति, अतः आकाशत्वं न जाति। यथा पृथिवीत्वं जाति किन्तु आकाशत्वं न जाति, कालत्वं कुत्र अस्ति, काले अस्ति, कालः एक एव, अतः कालत्वम् अपि न जाति। दिक्त्वं दिशि वर्तते, दिक् अपि एका वर्तते, अतः दिक्त्वमपि न सामान्यम्। तर्हि इदम् अस्माभिः ज्ञातव्यं, यत्र कुत्रापि त्वप्रत्ययः दृश्यते तत्र सर्वत्र त्वप्रत्ययं दृष्ट्वा जातिः इदं सामान्यम् इति नैव वक्तव्यम्। कदाचित् यथा गुरुत्वं, गुरुत्वं द्रवत्वं, गुरुत्वं किं, 24 गुणेषु गुरुत्वं गुणः, परत्वं गुणः, अपरत्वं गुणः। आकाशत्वं जातिः नास्ति, कालत्वं जातिः नास्ति, दिक्त्वं जातिः नास्ति। अपरं सामान्यं द्रव्ये गुणे कर्मणि च समवायसम्बन्धेन तिष्ठति, अयं विषयः भवद्भिः ज्ञातव्यो वर्तते। नान्यत्र अन्यत्र सामान्यं नैव तिष्ठति। तस्य अर्थः किमस्ति, द्रव्ये द्रव्यत्वं जातिः, गुणे गुणत्वं जाति, कर्मणि कर्मत्वं जाति, किन्तु सामान्ये विद्यमानं यत् सामान्यत्वं, तर्हि सामान्यत्वं जातिः नास्ति, सामान्यत्वं न जाति। कुतः सामान्यत्वं सामान्ये तिष्ठति, तर्हि सामान्ये सामान्यं न तिष्ठति, सामान्ये सामान्यं न तिष्ठति, द्रव्ये गुणे कर्मणि च सामान्यं तिष्ठति, सामान्ये सामान्यत्वं नास्ति, सामान्यत्वं जातिर्नास्ति। अत्र किम् अवगन्तव्यं, सामान्यत्वम् इति शब्दस्य प्रयोगं कर्तुं वयं शक्नुमः, सामान्ये सामान्यत्वं तिष्ठति किन्तु सामान्यत्वं न जाति इत्येव अवगन्तव्यं। विशेषत्वं न जाति, समवायत्वं न जाति, पदार्थत्वं जाति अस्ति न वा, तर्हि पदार्थत्वं जाति अस्ति न वा, प्रायः जनाः विचारयन्ति पदार्थत्वं जाति अस्ति, किन्तु इदानीं किं ज्ञातव्यं, सामान्यस्य नियमः कः, सामान्यस्य नियमः अस्ति सामान्यं द्रव्यगुणकर्मसु त्रिषु एव तिष्ठति, तानि त्रीणि विहाय अन्यत्र सामान्यं न तिष्ठति, इदं सम्यक् अवधेयं। तर्हि पदार्थत्वं कुत्र तिष्ठति, पदार्थत्वं तु सप्तसु पदार्थेषु तिष्ठति, अर्थात् द्रव्यगुणकर्माणि विहाय अन्यत्र सामान्य विशेष समवायादिषु अपि वर्तते। अतः यः कोऽपि पदार्थः यत्किमपि वस्तु द्रव्यगुणकर्माणि त्रीणि विहाय अन्यत्र तिष्ठति तत् सामान्यं न भवति, अतः पदार्थत्वम् अपि न जाति। अहं मन्ये एतावता भवतां तत्र संशयः नास्ति। इदानीम् अत्र अहम् एकं प्रश्नं पृच्छामि, भवन्तः तस्य उत्तरं चाट् बाक्स् मध्ये यस् नो वै एन् इति कृत्वा लिखन्तु। ये सारल्येन लिखितुं शक्नुवन्ति ते एव लिखन्तु, न तु सर्वेषां कृते। मम एकः अयं प्रश्नः अस्ति इदानीम्, आकाशे जाति तिष्ठति न वा इति मम प्रश्नः। भवन्तः चाट् बाक्स् मध्ये लिखन्तु यस और नो, वाई एंड एन। आकाशे, मम प्रश्नः सम्यक् अवगन्तव्यः, आकाशे जातिः तिष्ठति न वा, अस्ति न वा, अस्ति चेत् यस, नास्ति चेत् यन्। इदानीम् अत्र मया दृश्यमानं वर्तते न न न इति, एकम् आम् इति अस्ति, अस्तु यस् इति एकम्, अस्तु भवतु, सम्यक्, भवद्भिः सम्यक् भागः गृह्यमाणः वर्तते, धन्यवादः। इदानीम् अहं वदामि उत्तरं। पश्यन्तु, ह्यस्तनदिवसे मया उक्तमस्ति, इदं शास्त्रं तथा कठिनं नास्ति किन्तु तथा प्रतिभाति। किमर्थम्, अत्यन्तं लघुविषयाणां विषयेषु अत्र ध्यानं देयं भवति। पश्यन्तु, मम प्रश्नः किम् आसीत्, मम प्रश्नः आसीत् आकाशे जातिः तिष्ठति न वा, परन्तु प्रायः सर्वे उच्यते न, कुतः नोच्यते, तेषां दोषः नास्ति। किमर्थम्, इदानीमेव मया उक्तम् आकाशत्वं न जाति, कालत्वं न जाति, यतोहि जाति एक व्यक्तिमात्रवृत्तिस्तु न जाति, अतः आकाशे आकाशत्वं तिष्ठति, आकाशत्वं न जाति, तर्हि आकाशे जाति नास्ति इति सर्वैः प्रायः अवगम्यते, किन्तु इदं सत्यं नास्ति। कथम्, आकाशत्वं न जाति यद् उक्तं तत् सम्यक् अस्ति, आकाशत्वं न जाति, परन्तु आकाशे जाति तिष्ठति न वा इत्यत्र वक्तव्यम्, आकाशे जाति तिष्ठति। तत्र बहुभिः कैश्चित् तथा लिखितमपि अस्ति इति। तर्हि यथा पश्यन्तु, तर्हि आकाशे का जातिः अस्ति,
तदा आकाशे अस्ति आकाशत्वं जाति नास्ति किन्तु द्रव्यत्वं जाति अस्ति। द्रव्यत्वं कुत्र अस्ति? द्रव्यत्वं नवसु द्रव्येषु अस्ति। तर्हि आकाशे यदि द्रव्यत्वं न स्यात्, काले यदि द्रव्यत्वं न स्यात्, दिशि यदि द्रव्यत्वं न स्यात्, तर्हि नवद्रव्येषु कथं द्रव्यत्वं स्यात्? अतः आकाशत्वं न जाति इति एका वार्ता, आकाशे जाति न तिष्ठति इति अपरा वार्ता। द्वयोः मेलनं मास्तु। अतः आकाशे जाति तिष्ठति न वा इति प्रश्नस्य उत्तरं भवतु आकाशे जाति अस्ति, द्रव्यत्वं जाति आकाशे तिष्ठति। काले भी द्रव्यत्वं जाति तिष्ठति, यतोहि द्रव्यत्वं जाति नवसु द्रव्येषु तिष्ठति, तर्हि दिशि अपि द्रव्यत्वं जाति तिष्ठति। किन्तु तत्र अवगन्तव्यं किम्? आकाशे वर्तमानं यद् आकाशत्वं तत् न जाति, काले वर्तमानं यत् कालत्वं तन्न जाति, दिशि वर्तमानं यद् दिक्त्वं तच्च न जाति। अस्तु, अयं महत्वपूर्णः प्रश्नः। प्रायः साक्षात्कारेष्वपि एवं विधः प्रश्नः पृच्छन्ते। अत्यन्तं सामान्यः प्रश्नः, किन्तु कुत्रचित् ग्रन्थे एवं लिखितं न भवति, स्वयं तत्र चिन्तनीयं भवति। अस्तु, अहम् अग्रे गच्छामि इदानीं। इदानीं विशेषः अत्यन्तं महत्वपूर्णः विषयः अस्ति। यतोहि विशेषपदार्थस्य स्वीकरणादेव अस्य दर्शनस्य नाम वैशेषिकदर्शनमिति अस्माभिः चर्चितम्। अन्यानि अपि कारणानि सन्ति, किन्तु एवम् इदं कारणं। विश्वनाथपञ्चाननभट्टाचार्यः कारिकावल्यां स्वकीयकारिकावल्यां लिखति अन्त्यो नित्यद्रव्यवृत्तिर्विशेषः परिकीर्तितः। एतस्य अर्थम् अहं पश्चात् वदिष्यामि। नाम अन्त्यः नाम अन्ते अवसाने वर्तते इति अन्त्यः। यदा तस्य उदाहरणम् अहं दास्यामि तदा एव ज्ञानं भविष्यति। नित्यद्रव्यवृत्तिः नित्यद्रव्येषु वर्तते। पुनश्च अन्नं भट्टः तर्कसङ्ग्रहे लिखति नित्यद्रव्यवृत्तयो व्यावर्तकाः विशेषाः, नाम नित्यद्रव्येषु वर्तन्ते, व्यावर्तकाः भवन्ति विशेषाः इति। इदानीम् आगच्छन्तु, अवगच्छामः। अत्र चित्रद्वयम् अस्ति, काल्पनिकम् एव चित्रम्। एकः घटः अस्ति, एकः पटः अस्ति। इदानीं घटपटयोः भेदः अस्ति अभेदो वा? तर्हि सम्यक् भेदः अस्ति, घटः भिन्नः पटः भिन्नः। तर्हि अत्र भेदकं किं, कथं भेदः इति प्रश्नः पृच्छ्यते चेत् तत्र किं ज्ञातव्यं, तत्र कथं भेदः इति प्रश्ने सति किं वक्तव्यं? घटे घटत्वम् अस्ति, पटे पटत्वम् अस्ति। जाति व्यावर्तनं करोति, सामान्यं व्यावर्तकं भवति। अतः घटे घटत्वम् अस्ति, पटे पटत्वम् अस्ति, अतः घटपटयोः भेदः इति तत्र उत्तरं देयं भवति। परन्तु अपरं पश्यतु, अयम् एकः घटः अपरोऽपि घटः, द्वौ घटौ स्तः, द्वयोः घटयोः परस्परं भेदः अस्ति न वा? भेदः अभेदो वा? तर्हि द्वौ घटौ स्तः इत्युक्ते तत्र भेदः अस्ति। तर्हि भेदकं किं, कथं भेदः? तदा उत्तरं दातुं शक्यते। अत्र एकः रक्तः घटः, अपरः श्यामः घटः। तर्हि वर्णभेदेन तत्र व्यक्तिभेदः जातः इति उत्तरं दातुं शक्नुमः। इदानीम् अपरं पश्यन्तु, एकः रक्तः घटः, अपरोऽपि रक्तो घटः, आकारोऽपि समानः, जाति अपि तत्र जातिभेदोऽपि नास्ति, वर्णादिभेदोऽपि नास्ति। इदानीम् इमौ द्वौ घटौ स्तः, तर्हि द्वयोः घटयोः परस्परं भेदः अस्ति न वा? तर्हि अवश्यं वक्तव्यं तत्र भेदः अस्ति एव, यतोहि द्वौ घटौ स्तः, द्वयोः अभेदः नास्ति, भेदः एव अस्ति। तर्हि कथम् अनयोः भेदः सिद्ध्यति, भेदकं किम् इति प्रश्नः। तर्हि इदानीं जातिभेदोऽपि नास्ति, वर्णभेदोऽपि नास्ति, तर्हि किं भेदकम् इति प्रश्नः अत्र आगच्छति। अस्य प्रश्नस्य उत्तरम् अस्माभिः उच्यते कपालभेदात् घटभेदः। कपाल शब्दस्य अर्थः भवति घटस्य घटजनकः, घटजनिका मृत्तिका, यया मृत्तिकया घटः उत्पद्यते सा मृत्तिका एव कपालपदेन उच्यते। घटस्य अवयवः कपालः, यया मृत्तिकया घटः उत्पद्यते सा एव मृत्तिका कपालपदेन उच्यते। अस्माभिः दृष्टं तु नास्ति, परन्तु यत् श्रुतं वर्तते, कुलालः यदा घटं करोति, किञ्चित् दीर्घं घटं यदा करोति, तदा तत्र अर्धभागं पूर्वं रचयति, तदनन्तरं पुनः उपरितन अर्धभागं रचयति, द्वयोः मेलनं कृत्वा घटस्य निर्माणं करोति। तर्हि तत्र कपालद्वयमस्ति, अर्धभागस्थ एकः कपालः, उपरि भागे एकः कपालः, द्वयोः कपालयोः संयोगे सति घटः उत्पन्नः। तर्हि कपालद्वयोः संयोगात् घटः उत्पद्यते इति तत्र परम्परा वर्तते। परन्तु कपालद्वयं भवतु न वा,
मृत्तिकासु परस्परं तत्र संयोगस्तु अपेक्षित एव, कपाल संयोगस्तु अपेक्षित एव। कपाल संयोगं विना मृत्तिकासु परस्परं संयोगं विना घटः नोत्पद्यते, परन्तु व्याख्यान सौकर्याय कपालद्वये संयोगः इति उच्यते। अस्तु, तर्हि पश्यन्तु, कारणभेदे सति अवश्यं कार्यभेदः भवति। यथा एकः पटः करणीयः, सहस्रतन्तुभिः एकः पटः निर्मितः, तैरेव सहस्रतन्तुभिः अपूर्वपि पटः उत्पद्यते वा? नैव उत्पद्यते। तदर्थं तन्त्वन्तराणि अपेक्षितानि भवन्ति। तथैव येन कपालेन याभ्यां द्वाभ्यां कपालाभ्याम् एकः घटः निर्मितः, ताभ्यामेव द्वाभ्यां कपालाभ्याम् अपरः घटः उत्पद्यते न वा? नैव। तदर्थं कपालान्तरम् अपेक्षितम्। अतः एकस्य घटस्य जनकः कपालः भिन्नः, अपरस्य घटस्य जनकः कपालः भिन्नः इति कपालभेदात्, अवयवभेदात्, कारणभेदात् कार्यभेदः, अवयवभेदात् अवयविभेदः इति रीत्या कपालभेदात् घटे भेदः भवति। इदं तु आगतं, परन्तु इदानीं प्रश्नः, घटे भेदः कथं? कपालभेदात्। तर्हि पूर्वं कपालयोः परस्परं भेदः स्यात्, ततः एव घटभेदः सिद्ध्यति। एवं तर्हि कपाले कथं भेदः? अत्रापि जातिभेदः नास्ति, वर्णभेदोऽपि नास्ति। तर्हि अत्रापि इयमेव राति, कपालः अपि एकं द्रव्यं, तस्य जनकं तस्य अवयवः। कपालस्य अवयवस्य नाम अस्माभिः कल्पितं वर्तते कपालिका। कपालस्य अवयव मृत्तिका, कपालिका। तर्हि कपालिकाभिः कपालः उत्पन्नः। तर्हि याभिः कपालिकाभिः एकः कपालः उत्पन्नः, ताभिः कपालिकाभिः अपरः कपालः नोत्पन्नः इति कपालिकासु परस्परं भेदात् कपालभेदः इति वयं सुतरां वक्तुं शक्नुमः। पुनश्च प्रश्नः आगच्छति, कपालिकयोः कथं भेदः? तर्हि तदवयव भेदात्। तस्य अवयवस्य नाम अस्माभिः दत्तमस्ति अत्र चतुरणुकम् इति। चतुरणुकेषु कथं भेदः? पुनः प्रश्नः, त्रयश्रेणुभेदात्। तदवयव त्रयश्रेणुभेदात्। त्रयश्रेणुषु द्वयोः त्रयश्रेणुः कथं भेदः? तदवयव धेनुकभेदात्। द्वयोः धेनुकयोः कथं भेदः? तज्जनक तदवयव परमाणुभेदात्। एतावत् वयं गन्तुं शक्नुमः, परन्तु इतः परं वयं गन्तुं न शक्नुमः। कुतः? परमाणुषु परस्परं भेदः कथं? यतोहि परमाणोः अवयवाः न सन्ति, अन्तिमः अवयवः स एव परमाणु। तर्हि तत्र अवयवान्तराभावात् तत्र कथं परस्परं भेदः इति प्रश्नः अत्र आगच्छति। एतदर्थमेव अत्र वैशेषिकै किमुक्तं? परमाणुषु विशेषः नामकः पदार्थः विद्यते। तर्हि एकस्मिन् परमाणु एकः विशेषः, अपरस्मिन् परमाणु अपरः विशेषः इति विशेषेषु परस्परं भेदात् परमाणुषु भेदः, परमाणुभेदात् धेनुकभेदात् त्रयश्रेणुभेदः, एवं रीत्या घटभेदः। अतः विशेषाः नित्यद्रव्येषु परमाणुषु निवसन्ति, परस्परं भेदं कुर्वन्ति। अतएव नित्यद्रव्यवृत्तयो व्यावर्तकः विशेषः इति अन्नं भट्टेन लिखितम्। अन्त्यो नित्यद्रव्यवृत्तिः अन्त्यः तत्र कारिकावल्यां विश्वनाथ पञ्चानन्द भट्टाचार्येण लिखितम्। अन्त्यः अन्ते अवसाने वर्तत इति अन्त्य। अन्ते अवसाने परमाणुषु वर्तते अन्त्यः, यदपेक्षया विशेषो नास्ति इति भावः। अतः परमाणुषु विशेषाः तिष्ठन्ति, एवं रीत्या विशेषस्य सिद्धिर्भवति। परन्तु इदानीमपि प्रश्नस्य समाधानं सम्पूर्णरूपेण समाप्तं नास्ति। प्रश्नः इदानीम् इतोपि शक्यते, विशेषेषु परस्परं भेदः कथं भवति? यतोहि यावत् विशेषेषु परस्परं भेदः न भवति तावत् कथं परमाणुषु भेदः स्यात्? द्वयोः परमाणुः भेदः कथं स्यात् इति प्रश्नः अस्ति एव। तदापि तदा किमुच्यते नैयायिकैः वा वैशेषिकैः? विशेषः स्वतः व्यावृत्तः, विशेषस्तु स्वतः एव व्यावृत्तः। अन्यथा किं वक्तव्यं भवति? एकस्मिन् विशेषे पुनः विशेषान्तरं वर्तते, अपरस्मिन् विशेषे पुनः विशेषान्तरं वर्तते। तर्हि विशेषेषु भेदात् विशेषभेदः, एवं रीत्या अनवस्था स्यात्। अतः किमुच्यते? विशेषः स्वतः एव व्यावृत्तः, विशेषेषु भेदार्थं विशेषान्तरस्य अपेक्षा न भवति। यथा प्रदीपः किं करोति? प्रदीपः घटादीनां प्रकाशं करोति, घटादीन् प्रकाशयति, घटान् प्रकाशयति, घटादिपदार्थान् प्रकाशयति। किन्तु प्रदीपस्य प्रकाशार्थं प्रदीपान्तरस्य अपेक्षा भवति वा? नैव भवति। यथा प्रदीपः पदार्थान् अपि प्रकाशयति, स्वात्मानमपि प्रकाशयति, अतः एव स्वयं प्रकाशः इति उच्यते। तथैव विशेषः नित्यद्रव्येषु भेदं साधयति, किञ्च स्वस्मिन् अपि
विशेषान्तरेभ्यः भेदं साधयति, तदर्थं विशेषान्तरस्य अपेक्षा न भवति इति वैशेषिकानां सिद्धान्तः। तर्हि एवं रीत्या अस्माभिः विशेषस्य परिचयः अत्र सम्पादितः। अग्रे गच्छामः। तर्हि सामान्यस्य परिचयो जातः, अद्य विशेषस्य परिचयो जातः। इदानीं अयं विशेषः आसीत् पञ्चमः पदार्थः, इदानीं षष्ठपदार्थः समवायः। समवायस्य परिचयः प्रायः अस्माभिः कृतः वर्तते, यतोहि समवायः सम्बन्धः। तर्हि सम्बन्धस्य अध्ययनक्रमे समवायः अस्माभिः पठितः। तर्हि पञ्चसु स्थानेषु समवायसम्बन्धः भवति इति भवन्तः जानन्ति। अवयवावयविनो गुणगुणिनो क्रियाक्रियावतोः जातिव्यक्त्योः विशेषनित्यद्रव्ययोः सम्बन्धः समवायः। किन्तु अत्र किञ्चित् अधिकं जानीमः। समवायसम्बन्धः नित्यः भवति, समवायसम्बन्धस्य विनाशः न भवति। अत्र नित्यत्वं कथम् इति प्रश्नः आगच्छति, किन्तु अत्र यदि नित्यत्वम् इत्थम् इति अहं वदामि तत्र किञ्चित् सूक्ष्मतया गन्तव्यं भवति, अतः इदानीम् अहं तत्र न गच्छामि। सामान्यतः इदानीं भवन्तः सिद्धान्ततया ज्ञातुं शक्नुवन्ति, तद् नैयायिकानां मते समवायसम्बन्धः नित्यः भवति, तत्र युक्तयः सन्ति। इदानीम् अपरः विषयः ज्ञातव्यः, यः समवायसम्बन्धेन तिष्ठति सः समवेतः इति उच्यते। एते केचन पारिभाषिकशब्दाः। समवेतः शब्दः आगच्छति, शास्त्रे भवन्तः पठन्ति। समवायशब्दस्य प्रयोगः भवति, यथा तर्कसङ्ग्रहे पठ्यते चेत् तत्र समवायकारणस्य लक्षणम् आगच्छति, यत् समवेतं कार्यम् उत्पद्यते तत् समवायकारणं। तर्हि एतस्य शब्दस्य अर्थः यदि अवगम्यते तर्हि तत्र शाब्दबोधः सम्यक्तया भवति। तर्हि समवेतः शब्दस्य कः अर्थः? यः समवायसम्बन्धेन तिष्ठति सः समवेतः इति उच्यते। पुनश्च यस्मिन् समवायसम्बन्धेन तिष्ठति सः समवायी इति उच्यते। समवायी एकम् उदाहरणम् अहं वदामि। गन्धवान् घटः इति अस्माकम् इदम् उदाहरणमस्ति। तर्हि गन्धः समवायसम्बन्धेन घटे तिष्ठति, गन्धः समवायसम्बन्धेन घटे तिष्ठति। तर्हि गन्धः समवेतः, घटः समवायी। यतोहि गन्धः तिष्ठति, यः तिष्ठति सः समवेतः, यः समवायसम्बन्धेन तिष्ठति। तर्हि गन्धः समवायसम्बन्धेन तिष्ठति अतः गन्धः समवेतः, घटे गन्धः समवायसम्बन्धेन तिष्ठति अतः घटसमवायी। अत्र उदाहरणान्तराणि भवन्तः स्वयं स्वीकुर्वन्तु। यथा घटः कपाले तिष्ठति समवायसम्बन्धेन, तर्हि तत्र किं भवति? शब्दः श्रूयते एव इति मन्ये अहं। यदि न श्रूयते चेत् भवन्तः सूचयन्तु, मम सङ्केतं कुर्वन्तु। घटः गन्धः समवायसम्बन्धेन घटे तिष्ठति, नाम तत्र समवायसम्बन्धः अस्ति। घटः समवायसम्बन्धेन कुत्र तिष्ठति? घटः समवायसम्बन्धेन कपाले तिष्ठति, घटस्य अवयवः कपालः। तर्हि तत्र तस्मिन् उदाहरणे किं भविष्यति? घटः समवेतः भविष्यति, कपालः समवायी भविष्यति। पुनश्च घटे घटत्वमपि वर्तते। तर्हि घटे घटत्वं समवायसम्बन्धेन वर्तते। तत्र तस्मिन् उदाहरणे किं भविष्यति? घटत्वं समवेतं, घटः समवायी। तर्हि एवम् उदाहरणेषु यः तिष्ठति सः समवेतः, समवायसम्बन्धेन यः तिष्ठति सः समवेतः, यस्मिन् समवायसम्बन्धेन तिष्ठति सः समवायी। एते पारिभाषिकशब्दाः सन्ति। अत्र अपरस्यापि पारिभाषिकशब्दद्वयस्य परिचयम् अहं कारयामि। प्रतियोगी अनुयोगी, प्रतियोगी अनुयोगी। प्रतियोगी अनुयोगी शब्दाः बहुत्र प्रयुज्यन्ते। प्रसंगानुसारं तस्य अर्थः ग्राह्यः। एकत्र एकः अर्थः ज्ञातः चेत् स एव अर्थः सर्वत्र ग्राह्यः इति न। अत्र इदानीम् अस्माभिः यत् चर्च्यते किं तत्र सम्बन्धस्य विषये, सम्बन्धस्य चर्चायाः अवसरे प्रतियोगी शब्दस्य कः अर्थः भवति, अनुयोगी शब्दस्य कः अर्थः भवति इति अहं वक्तुम् इच्छामि इदानीं। तर्हि इदानीं यत् उदाहरणमस्ति अस्माकं पश्यन्तु। यत् सम्बन्धः अस्माभिः गृहीतः वर्तते समवायसम्बन्धः। तर्हि समवायसम्बन्धेन गन्धः घटे तिष्ठति, इदमेव उदाहरणमस्ति, गन्धवान् घटः। तर्हि इदानीं गन्धघटयोः सम्बन्धः कः अस्ति? सम्बन्धः अस्ति समवायसम्बन्धः, अयं समवायसम्बन्धः। तर्हि सम्बन्धस्य एकः प्रतियोगी भवति, सम्बन्धस्य अपरः अनुयोगी भवति। तर्हि यः तिष्ठति सः प्रतियोगी, यः तिष्ठति सः तस्य सम्बन्धस्य प्रतियोगी इति ज्ञातव्यं, यस्मिन् तिष्ठति सः सम्बन्धस्य अनुयोगी। अयं नियमः केवलं समवायसम्बन्धस्थले इत्येव न, यत्र कुत्रापि सम्बन्धसामान्यस्थले यस्य सम्बन्धस्यापि उदाहरणं स्वीकुर्वन्तु, तत्र एवं प्रयोगं कर्तुं शक्नुवन्ति। अत्र गन्धः घटे समवायसम्बन्धेन तिष्ठति, तर्हि सम्बन्धः समवायः। तर्हि अत्र समवायसम्बन्धस्य प्रतियोगी कः?
इत्युक्ते अत्र समवायसम्बन्धस्य प्रतियोगी गन्धः। यः समवेत स एव समवायसम्बन्धस्य प्रतियोगी। तर्हि अनियोगी कः? अनियोगी घटः। यतोहि घटे गन्धसमवायसम्बन्धेन तिष्ठति। तर्हि यः येन सम्बन्धेन तिष्ठति सः तस्य सम्बन्धस्य प्रतियोगी। तर्हि यस्मिन् येन सम्बन्धेन तिष्ठति सः तस्य सम्बन्धस्य अनियोगी। तर्हि गन्धः तिष्ठति अतः गन्धः प्रतियोगी समवायसम्बन्धस्य, घटे तिष्ठति घटः अनियोगी। यदि अत्र वयम् उदाहरणान्तरं चिन्तयामः, यथा संयोगसम्बन्धस्य उदाहरणं स्वीकुर्मः। संयोगसम्बन्धेन घटवद्भूतलम् इति उदाहरणम् अस्माभिः कल्पितं। घटवद्भूतलं सम्बन्धः तत्र भविष्यति संयोगसम्बन्धः, यतोहि घटः भूतले संयोगसम्बन्धेन तिष्ठति। घटः अपि द्रव्यं, भूतलमपि द्रव्यं। तर्हि घटः भूतले संयोगसम्बन्धेन तिष्ठति। तर्हि तत्र संयोगसम्बन्धस्य प्रतियोगी कः भविष्यति? घटः भविष्यति। यदि घटः भूतले तिष्ठति तत्र संयोगसम्बन्धस्य प्रतियोगी घटः, अत्र पुनश्च संयोगसम्बन्धस्य अनियोगी भूतलम्। एतत् भवती अवगतमेव मन्ये इति। अहम् अत्रापि एकं प्रश्नं प्रष्टुमिच्छामि। इदमेव उदाहरणं स्वीकरोमि। अहम् उदाहरणं न परिवर्तयामि। गन्धवान् घट इति प्रयोगः अस्ति। गन्धवान् घट इति प्रयोगः। गन्धवान् घट इति प्रयोगे अत्र प्रतियोगी कः? गन्धः। कस्य प्रतियोगी? मम प्रश्नः। भवन्तः लिखन्तु, अहं पश्यामि। मम प्रश्नः किम् अस्ति? ये लिखितुं शक्नुवन्ति सारल्यन्ते एव लिखन्तु। गन्धः वान् घट इति उदाहरणे प्रतियोगी अनियोगी इति प्रश्नः अस्ति। तर्हि गन्धः प्रतियोगी इति तु ज्ञातं, परन्तु प्रश्नः अस्ति गन्धः कस्य प्रतियोगी? अहं किञ्चित् पश्यामि चाट् बाक्स् मध्ये कश्चित् किमपि लिखितं न वा। घटस्य समवायसम्बन्धस्य एवं घटस्य। अस्तु, एवं मम मन यः भावः मनसि अस्ति प्रायः स एव तथैव भवति। अत्र इदमेव अयमेव भ्रमः भवति। भ्रमः कथं? मम प्रश्नः किम् अस्ति? मम प्रश्नः अस्ति गन्धः प्रतियोगी इति तु ज्ञातं। कस्य प्रतियोगी? प्रायः 90% जनाः वदन्ति घटस्य प्रतियोगी। तदेव नैव वक्तव्यं। घटस्य प्रतियोगी नास्ति। घटस्य प्रतियोगी न भवति गन्धः, समवायसम्बन्धस्य प्रतियोगी। सत्यम्। अत्र इदानीं प्रायः सर्वे समवायसम्बन्धः इति लिख्यमानं वर्तते, न तु घटस्य। घटस्य गन्धस्य प्रतियोगी अनियोगी न भवति। न तु गन्धस्य कश्चन प्रतियोगी अनियोगी वा, न तु घटस्य कश्चन प्रतियोगी अनियोगी वा, सम्बन्धस्य प्रतियोगी अनियोगी भवतः। तर्हि गन्धवान् घट इत्यस्मिन् उदाहरणे गन्धः घटे समवायसम्बन्धेन तिष्ठति, अतः समवायसम्बन्धस्य प्रतियोगी घटः, समवायसम्बन्धस्य अनियोगी गन्धः। न तु घटस्य प्रतियोगी गन्धः, गन्धस्य अनियोगी घट इत्यादिकं न वक्तव्यं। समवायसम्बन्धस्य प्रतियोगी गन्धः, समवायसम्बन्धस्य अनियोगी घटः। तथैव घटवद्भूतलम् इति उदाहरणं स्वीक्रियते चेत् संयोगसम्बन्धस्य प्रतियोगी घटः, संयोगसम्बन्धस्य अनियोगी भूतलम्। भूतलस्य प्रतियोगी घटः, घटस्य अनियोगी भूतलम् इत्यादिकं न वक्तव्यम्। इदानीं भवद्भिः तत्र संशयादिकं नास्ति इति मन्ये। इदानीम् अग्रे गच्छामि अहम्। समवायसम्बन्धस्य परिचयः क्रियमाणः वर्तते। इदानीम् अभावस्य परिचयं कुर्मः। एकं क्षणम्। अभावपरिचयः। तत्र न्यायवैशेषिकदर्शनानुसारम् अभावः चतुर्विधः भवति। अभावः चतुर्विधः। तेषां चतुर्णाम् अभावानां नामानि अत्र सन्ति। प्रागभावः, प्रध्वंसाभावः, अत्यन्ताभावः, अन्योन्याभावः। प्रत्येकस्य उदाहरणं चिन्तयामः। प्रागभावः। कार्योत्पत्तेः पूर्वं विद्यमानः अभावः प्रागभावः भविष्यति इति प्रतीतिसिद्धः। कार्यस्य उत्पत्तेः पूर्वं यः अभावः विद्यते। यथा पश्यन्तु, कुलालः अस्ति। कुलालस्य गृहे गच्छन्तु। कुलालः किञ्चित् कुर्वन् अस्ति। जलम् आनयति, तत्र मृत्तिकासु जलं स्थापयति, एवं तत्र पिण्यभावार्थं प्रयत्नादिकं करोति। कुलालस्य व्यापारं दृष्ट्वा अस्माभिः इदानीं वक्तुं शक्यते किञ्चित् कालानन्तरम् अत्र घटः भविष्यति, कुलालः घटस्य निर्माणं करिष्यति इति। तर्हि इदानीं
घटस्य निर्माणं करिष्यति, घटः भविष्यति, तर्हि वर्तमानकाले घटः अस्ति न वा? तर्हि इति प्रश्ने यदि वर्तमानकाले घटः नास्ति तर्हि वर्तमानकाले घटस्य अभावः अस्ति। तर्हि कार्यस्य घटस्य उत्पत्तेः पूर्वं यः अभावः अस्माभिः प्रतीतः तस्य अभावस्य नाम भवति प्रागभावः। प्राक् नाम पूर्वं, पूर्वं विद्यमानः अभावः प्रागभावः। प्रागभावस्य प्रत्यक्षं वयं कथं कर्तुं शक्नुमः? तदर्थं शब्दप्रयोगः कथं क्रियते? तर्हि भविष्यति। अत्र घटो नास्ति इति उच्यते चेत् तत्र प्रागभावस्य चर्चा क्रियते इति न ज्ञायते। यदि भवान् प्रागभावं वक्तुम् इच्छति तर्हि किं वक्तव्यम्? अत्र भूतले घटः, अत्र घटः भविष्यति, कुलालस्य गृहे घटः भविष्यति। तर्हि घटः भविष्यति इत्यनेन किं ज्ञायते? इदानीं घटस्य प्रागभावः वर्तते। तर्हि कार्यस्य उत्पत्तेः पूर्वं यः अभावः भवति तस्य अभावस्य नाम अस्ति प्रागभावः। द्वितीयः अभावः अस्ति प्रध्वंसाभावः। नाशकाले प्रहारादेन अनन्तरं यथा एकः घटः अस्माकं समक्षं स्थापितः वर्तते, तं तस्य उपरि दण्डेन प्रहारं करोतु। तर्हि दण्डप्रहारादि अनन्तरं घटे दण्डप्रहारं वेगेन करोतु, तर्हि दण्डप्रहारादि अनन्तरं किं भविष्यति? घटः नश्यति। परन्तु अहं तत्र वदामि, घटे यदा भवान् दण्डप्रहारं करोति तर्हि दण्डप्रहारानन्तरं तत्र किञ्चित् उत्पद्यते, तत्र किञ्चित् उत्पद्यते। किम् उत्पद्यते भो? भवान् कथं वदति उत्पद्यते? तत्र नश्यति। तर्हि अहं वदामि नैव, तत्र उत्पद्यते। किम् उत्पद्यते? अभावः उत्पद्यते। इदानीं घटस्य अभावः उत्पन्नः, इदानीं घटः नास्ति, घटः ध्वस्तः। तर्हि यः अभावः उत्पन्नः तस्य अभावस्य नाम अस्ति प्रध्वंसाभावः। तर्हि घटादौ दण्डप्रहारादि अनन्तरं यः अभावः उत्पन्नः तस्य अभावस्य नाम अस्ति प्रध्वंसाभावः। तर्हि नाशकाले विद्यमानः अभावः प्रध्वंसाभावः। तदर्थं शब्दप्रयोगः अस्माभिः कथं क्रियते? ध्वस्तः, नष्टः। इदानीम् अस्माभिः किम् उच्यते? इदानीं घटो ध्वस्तः, घटः विनष्टः इत्यादि शब्दस्य प्रयोगः अस्माभिः विधीयते। तर्हि नष्टः, ध्वस्त इत्यादि शब्दप्रयोगेन यस्य घटो ध्वस्त इत्यस्य अर्थः घटः पूर्वम् आसीत्, इदानीं घटः न विद्यते। तर्हि इदानीं घटः न विद्यते नाम इदानीं घटस्य अभावः विद्यते। घटः ध्वस्त इति कथनेन अभावस्य बोधं वयं कुर्मः। तर्हि अनया प्रतीत्या यः अभावः बुध्यते तस्य अभावस्य नाम भविष्यति प्रध्वंसाभावः। तर्हि पश्यन्तु, यदा घटः भवति, घटस्य उपस्थितदशायां घटस्य प्रागभावोऽपि न भवति, घटस्य प्रध्वंसाभावोऽपि न भवति। घटः अस्ति इत्युक्ते तस्मिन् समये घटस्य प्रागभावः नास्ति। प्रागभावः कदा अस्ति? घटस्य उत्पत्तेः पूर्वं घटस्य प्रागभावः। घटो भविष्यति वयं कदा वदामः? यावत् घटः न भवति। यदा घटः उत्पन्नः तदनन्तरं घटो भविष्यति इति वयम् अपरस्य घटस्य कृते वक्तुं शक्नुमः। परन्तु यः घटः उत्पन्नः, इदानीं घटः स एव तमेव घटम् आदाय घटो भविष्यति इति वयं न वदामः। अतः यदा घटः नासीत् पूर्वं तदा घटस्य प्रागभावः आसीत्। इदानीं घटः उत्पन्नः, इदानीं घटस्य प्रागभावः नास्ति। घटः यदा उत्पद्यते तदा प्रागभावः विनश्यति। यदा कार्यम् उत्पद्यते तदा प्रागभावः विनश्यति। इदानीं घटः अस्ति, तत्र दण्डप्रहारः विहितः। तर्हि दण्डप्रहारानन्तरम् इदानीं घटः नास्ति, इदानीं घटस्य प्रध्वंसाभावो वर्तते। तर्हि यस्मिन् काले प्रध्वंसाभावो वा वर्तते, प्रागभावो वा वर्तते, तस्मिन् काले सः प्रतियोगी उच्यते। यस्य अभावस्य चर्चा अस्माभिः क्रियते सः प्रतियोगी। घटस्य अभावस्य चर्चा अस्माभिः क्रियते, तर्हि घटस्य एकं नाम अस्माभिः दत्तं प्रतियोगी। पश्यन्तु, पूर्वमपि सम्बन्धस्य विषये भी अस्माभिः प्रतियोगी अनियोगी शब्दस्य व्यवहारः कृतः, किन्तु सः व्यवहारः भिन्नः। सम्बन्धस्थले अभावस्थले यः प्रतियोगी शब्दस्य व्यवहारः क्रियते सः व्यवहारः भिन्नः। अतः सर्वत्रैव प्रतियोगी शब्दं श्रुत्वा तत्र प्रसङ्गः ज्ञातव्यः। सम्बन्धस्य विषये चर्चा क्रियमाणा वर्तते अथवा अभावस्य चर्चा भवति इति ज्ञातव्यं भवति। इदानीम् अभावस्य चर्चा क्रियते, घटस्य अभावः, घटस्य ध्वंसः, तर्हि घटः प्रतियोगी, घटो भविष्यति, घटः प्रतियोगी प्रागभावस्य। एवं तर्हि अयं प्रागभावस्य परिचयः जातः, प्रध्वंसाभावस्य परिचयः जातः। तृतीयः अभावः अस्ति अस्माकम् अत्यन्ताभावः। प्रतियोगिनः अवर्तमानदेशे विद्यमानः। पश्यन्तु, यस्मिन् काले प्रतियोगी भवति, यथा घटाभावस्य चर्चां कुर्मः, घटस्य अभावः, तर्हि घटः प्रतियोगी, यस्य अभावः गृह्यते सः प्रतियोगी। तर्हि घटः कुत्रचित् अन्यत्र देशे काले वा वर्तते। अत्र इदानीम् अस्माकं गृहे घटः नास्ति इति प्रतिसिद्धः। गृहे गौ नास्ति, वयं नास्ति इति वदामः खलु, नास्ति। तर्हि गृहे गौ नास्ति,
तर्हि गृहे गौ नास्ति इत्यस्य अर्थः गौ कुत्रचित् अन्यत्र अस्ति, वने अस्ति, परन्तु गृहे नास्ति। गोः सत्ता वर्तते, कुत्रचित् गौ अस्ति परन्तु अत्र नास्ति। अतः इदानीम् अस्मिन् गृहे गौ नास्ति। तर्हि गौ नास्ति इत्यनेन किम् उच्यते? गोः अभावः उच्यते। गौ नास्ति नाम गोः अभावः वर्तते इदानीं। तर्हि यः अभावः नास्ति शब्देन यः अभावः बोध्यते, अवगम्यते, तस्य अभावस्य नाम भवति अत्यन्ताभावः। यथा वायोः रूपं नास्ति, तो वायोः रूपं नास्ति, रूपं कुत्रचित् अन्यत्र अस्ति, रूपं पृथिव्याम् अस्ति, जले अस्ति, तेजस्य अस्ति, तर्हि रूपस्य अभावः, वायोः रूपं नास्ति तर्हि वायोः रूपस्य अभावः वर्तते। तर्हि वायोः रूपं नास्ति इति शब्दप्रयोगेन यः अभावः अवगम्यते तस्य अभावस्य नाम अस्ति अत्यन्ताभावः। अत्यन्ताभावः, अत्यन्ताभावः नित्यः भवति। अस्य नित्यत्वमपि वस्तुतः कथम् इति प्रश्नः चेत् अत्र बोधार्थं महान् समयः अपेक्षितः भवति, युक्त्यादिकम् अपेक्षितं भवति इति अहं तत्र इदानीं न गच्छामि। अत्यन्ताभावः नित्यः भवति, नोत्पद्यते, न विनश्यति। परन्तु अत्र अस्माभिः इदानीं यद् अवगन्तव्यं किमस्ति इति चेत्, यथा वन्द्यापुत्रस्य अभावः अस्ति न वा इति प्रश्नः, वन्द्यापुत्राभावः। तर्हि तत्र न्यायसिद्धान्तः वदति वन्द्यापुत्राभावः इति वन्द्यापुत्रस्य अत्यन्ताभावो न भवति। अभावः तस्यैव भवति यस्य प्रतियोगी अपि भवति कुत्रचित्, कस्मिंश्चित् देशे कस्मिंश्चित् काले प्रसिद्धस्यैव अत्यन्ताभावः भवति। यस्य सर्वथैव अप्रसिद्धिः अस्ति, यद्वस्तु सर्वथैव अप्रसिद्धं कस्मिन्नपि देशे कस्मिन्नपि काले नास्ति, सर्वथैव अप्रसिद्धं, तस्य अत्यन्ताभावोऽपि न भवति, अप्रसिद्ध एव भवति। अतः वन्द्यापुत्रस्य सत्ता एव नास्ति, तर्हि यस्य सत्ता एव नास्ति तस्य अभावस्यापि सत्ता न भवति। अतः घटस्य अभावः इति वयं वक्तुं शक्नुमः, यतोहि घटस्य सत्ता अस्ति, घटः कुत्रचित् अन्यत्र देशे काले विद्यते, अस्मिन् देशे काले घटः नास्ति, अतः अस्मिन् देशे काले घटस्य अत्यन्ताभावः अस्ति। किन्तु वन्द्यापुत्रस्य सत्ता एव नास्ति, अस्तित्वमेव नास्ति कस्मिन्नपि देशे कस्मिन्नपि काले, अतः वन्द्यापुत्रः नास्ति इति वयं वक्तुं न शक्नुमः इति न्यायसिद्धान्तः। अत्र दर्शनवेदेन मतान्तराणि सन्ति एव। इदानीम् आगच्छामः, गृहे गौ नास्ति। तर्हि गृहे गौ नास्ति, गौ कुत्रचित् अन्यत्र देशे अस्ति अथवा पूर्वम् आसीत्, पूर्वकाले आसीत्, वर्तमानकाले नास्ति, अन्यस्मिन् देशे काले च गौ अस्ति, आसीत्, इदानीं नास्ति। तर्हि गौ नास्ति इति शब्देन यः अभावः अस्माभिः बोध्यते तस्य अभावस्य नाम भवति अत्यन्ताभावः। अन्यन्याभावः, चतुर्थ अभावः अन्यन्याभावः, परस्परं भेदः। अन्यन्याभावः नाम परस्परं भेदः। न इति प्रतिदिसिद्ध, न शब्देन व्यवहारः भवति अन्यन्याभावस्य। न गृहं न गौ, गृहं न गौ, गृहे न गौ इति एका प्रतीतिः, गृहं न गौ इति अन्या प्रतीतिः। गृहे गौ भवतु, तस्मिन्नपि काले गृहं न गौ। यदा गृहे गौ नास्ति तदापि गृहं न गौ। यदा सायंकाले गौ गृहे आगमिष्यति तस्मिन् समये गृहे गौ नास्ति इति न वदामः, तत्र गोः अत्यन्ताभावः गृहे नास्ति, किन्तु तस्मिन्नपि समये गृहं गौ नास्ति। गोः गृहस्य च परस्परं भेदः अस्ति, तर्हि यः भेदः तस्य भेदस्य नाम भवति अन्यन्याभावः। गृहं न गौ। यथा जलं घटे वर्तते, जलवान् घटः अस्ति, जलवान् घटः, घटे जलं नास्ति इति वयं न वदामः। घटे जलं वर्तते, जलस्य अत्यन्ताभावो न वर्तते, किन्तु जलं न घटः, जलं न घटः, घटः न जलं, परस्परम् अन्यन्याभावः, परस्परं भेदः। तर्हि जलघटयोः यः भेदः अस्ति तस्य भेदस्य नाम भवति अन्योन्याभावः। तर्हि एते चत्वारः अभावः अस्माभिः चर्चिताः, प्रागभावः, प्रध्वंसाभावः, अत्यन्ताभावः, अन्योन्याभावः। इदानीं पुनः तत्रैव किञ्चित् वदामि। प्रागभावः अनादिः शान्तः। प्रागभावस्य परिचयः। प्रागभावः कीदृशः अस्ति इत्युक्ते प्रागभावः अनादिः अस्ति। प्रागभावस्य उत्पत्तिः न भवति। यथा भवन्तः चिन्तयन्तु, एकः घटः कुलालस्य गृहे जायमानः वर्तते, वयं किं वदामः? घटः भविष्यति। तर्हि अस्मिन् वर्तमानकाले सः घटः अस्ति वा? यः घटः भविष्यति किञ्चित् कालानन्तरं, सः घटः इदानीं वर्तमानकाले अस्ति वा? नास्ति। तर्हि इदानीं घटः नास्ति, घटः भविष्यति, इदानीम् अपि नास्ति, एकदिनपूर्वमपि सः घटः नासीत्, अनादिकालात् पूर्वं कदापि सः घटः नासीत् एव। यः घटः कदापि इतः पूर्वं नासीत् स एव घटः इदानीं भविष्यति। अतः प्रागभावस्तु अनादिकालतः विद्यते। तर्हि प्रागभावः अनादिः भवति, तस्य आदि नास्ति। इतः आरभ्य प्रागभावः उत्पन्नः, यस्मिन् समये प्रागभावः उत्पन्नः इति नास्ति। प्रागभावः कदापि नोत्पन्नः, अनादि। यः घटः
किञ्चित् कालानन्तरं भविष्यति सः घटः कदापि नासीत्। अतः अयम् अनादि अस्ति, किन्तु शान्तः अस्ति, अन्तेन सहितः शान्तः। तस्य विनाशः भवति, प्रागभावस्य विनाशः भवति। यदा कार्यम् उत्पद्यते, यदा घटः उत्पद्यते तदा घटस्य प्रागभावः विनश्यति। कार्यस्य उत्पत्तौ प्रागभावः विनश्यति, अतः प्रागभावः अनादिः शान्तः। प्रध्वंसाभावः सादिरनन्तः। प्रध्वंसाभावः सादि अस्ति, सादि नाम तस्य आदि अस्ति, उत्पन्नः भवति। यदा घटे दण्डप्रहारः विहितः तर्हि दण्डप्रहारेण घटः किम् उत्पन्नं, ध्वंसः उत्पन्नः, प्रध्वंसाभावः। स एव ध्वंसः इति उच्यते, स एव प्रध्वंसाभावः इति उच्यते। प्रध्वंसाभावः उत्पन्नः, तर्हि यदा घटस्य ध्वंसः अस्माभिः कृतः तर्हि प्रध्वंसाभावः उत्पन्नः। स ध्वंसः अनन्तकालपर्यन्तं तिष्ठति, ध्वंसस्य पुनः ध्वंसः न भवति, अतः अयं प्रध्वंसाभावः अनन्तः इति उच्यते। अस्य अन्तः नास्ति, अनन्तः वर्तते। अनन्तः नाम अस्य विनाशः न भवति, संख्या अत्र नोच्यते, अस्य अन्तः नास्ति, विनाशः न भवति। तर्हि प्रध्वंसाभावः उत्पद्यते किन्तु न विनश्यति। पश्यन्तु, अत्र बहु वैलक्षण्यमस्ति अभावे। एकः अभावः अस्ति प्रागभावः, नोत्पद्यते कदापि, न उत्पद्यते किन्तु विनश्यति। अपरः द्वितीयः अभावः अस्ति प्रध्वंसाभावः, उत्पद्यते किन्तु पुनः कदापि न विनश्यति। कदाचित् जनाः, छात्राः एवं प्रश्नं कुर्वन्ति, एकः घटः विनष्टः, पुनः अस्माभिः संयोगेन घटस्य निर्माणं कृतं, तर्हि इदानीं तु घटः एव अस्ति, घटस्य ध्वंसस्तु, तर्हि ध्वंसस्य नाशो जातः इदानीम् इति केचन पृच्छन्ति। तत्र एवं ज्ञातव्यं, यथा अहम् एकम् उदाहरणं ददामि। एकः पटः अस्ति, सहस्रतन्तुकपटः, तर्हि तन्तुभिः एकः पटः निर्मितः। इदानीं तन्तूनां निष्कासनं कृतं सर्वथैव, पुनः यथा पूर्ववत् पुनः पटः निर्मितः। इदानीं पूर्वं यः पटः आसीत् तेनैव तन्तूना निर्मितः, सहस्रतन्तुभिः निर्मितः पटः, तन्तूनां विना विच्छेदे सति पुनः संयोगेन पुनः नवीनः यः पटः उत्पन्नः, द्वयोः पटयोः परस्परं भेदः भवति न वा इति प्रश्नः। तर्हि इदानीं प्रायः सर्वे उच्यते एव, तयोः पटयोः परस्परं भेदः भवति। यद्यपि तन्तवः ते एव तन्तवः, परन्तु ताभिः तन्तुभिः निर्मितः प्रथमः पटः अपरः, सः पटः नष्टः, इदानीं यः पटान्तरं प्रथमः विनष्टः यः पटः, स एव पटः इदानीम् उत्पन्नः इति नास्ति, पटान्तरम् उत्पन्नं वर्तते। अतः एकदा यस्य कार्यस्य विनाशः भवति, पुनः स एव न आगच्छति, तादृशः कश्चन अन्यः आगन्तुं शक्नोति। अतः प्रध्वंसाभावः यदा एकवारम् एकदा उत्पद्यते तस्य पुनः विनाशः न भवति, अतः अनन्तः इति उच्यते। तृतीयः अस्ति अस्माकं अत्यन्ताभावः। अत्यन्ताभावस्य विषये मया उक्तं नित्य इति। कथं नित्यत्वम् इति अहम् इदानीं व्याख्यानं न करोमि, अत्र समयः अपेक्षितः भवति, उदाहरणानि अपि अपेक्षितानि भवन्ति। पुनश्च अन्योन्याभावः अपि नित्यः भवति। अन्योन्याभावस्य अपरं नाम अस्ति भेदः। अन्योन्याभावः भेदः, घटो न पट, न शब्देन प्रतीतिः, अत्यन्ताभावस्थले नास्ति शब्देन प्रतीतिः, घटो न पट इत्यादि शब्दस्य प्रयोग। घटः न पट, तर्हि घटपट अत्र तु नित्यः, अत्र तु चिन्ता नास्ति, सर्वे अवगम्यते एव। घटः कदापि पटः भवितुं न शक्नोति, पटः कदापि घटः भवितुं न शक्नोति, तर्हि घटपटयोः भेदः सर्वथा नित्यः वर्तते। अतएव नैयायिकैः किम् उच्यते, आत्मप्रकरणे तत्र मोक्षावस्थायां जीवब्रह्मणो जीवपरमात्मनो अभेदः भविष्यति इति मतमस्ति, परन्तु नैयायिकानां मतमस्ति जीवात्मा भिन्नः अस्ति, परमात्मा भिन्नः अस्ति, तयोः भेदस्तु नित्यः भवति, भेदस्य विनाशः एव न भवति, अतः जीवब्रह्मणो ऐक्यं न सम्भवति इति तत्र नैयायिकानाम् अथवा द्वैतवादिनां सिद्धान्तः भवति। अपरः विषयः अस्ति यस्य भावः सप्रतियोगी। अस्य अर्थः अस्माभिः पूर्वमेव चिन्तितं वर्तते। यदा वयम् अभावस्य चर्चां कुर्मः तदा अस्माभिः किं ज्ञातव्यं, यस्य अभावः क्रियते स प्रतियोगी भवति। यस्य अभावः स प्रतियोगी, तर्हि घटस्य अभावस्य चर्चा क्रियते चेत् घटः प्रतियोगी, तस्य नाम अस्माभिः दत्तं। यस्य अभावः क्रियते, यस्य अभावस्य चर्चा भवति स प्रतियोगी शब्देन क्रियते। प्रतियोगी इति एकः पारिभाषिकः शब्दः। तर्हि यत्र कुत्रापि प्रतियोगी शब्दः आगच्छति तत्र अवगन्तव्यम् अभावस्य चर्चा क्रियमाणा वर्तते वा, सम्बन्धस्य चर्चा क्रियमाणा वर्तते वा इति अवगत्य एव तस्य व्याख्यानम् अस्माभिः करणीयम्। प्रसङ्गानुसारं पारिभाषिकशब्दानाम् अर्थाः भिन्नाः भिन्नाः भवितुं शक्नुवन्ति। यथा उपाधिशब्दस्य बहुत्र बहुविधः अर्थः आगच्छति। अहं मन्ये एतावत् पर्याप्तं वर्तते इदानीं व्याख्यानम्। इदानीम् अहं ये प्रश्नाः सन्ति तदर्थं येषां मनसि प्रश्नाः सन्ति ते प्रश्नं कर्तुं शक्नुवन्ति।